वत्सोत्रोत्पन्नोऽहं दीप्यन्नां शर्माहं मम हृद्रोगनाशार्थं ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाच ते गोरोहितस्य वर्णेन तेन त्वापरिं दद्मसि। परिं बोल गया। ओम सूर्यमुदयताम् इति मंत्रस्य ब्रह्मा ऋषिः सूर्यः देवता अनुष्ठुप् छन्दः मम हृद्रोगनाशार्थं जपे विनियोगः। ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदद्मसि। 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 ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदद्मसि।
ओमनुसूर्यमुदेतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि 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 ओमनुसूर्यमुदेतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि
ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि ओम अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि
ओम अनुसूर्यमुदेतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। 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 ओम अनुसूर्यमुदेतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि।
ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि। ॐ अनुसूर्यमुदयतां हृद्योतो हरिमाचते गोरोहितस्य वर्णेन तेन त्वापरिदध्मसि।